अभिवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ताप्रसारणे। सर्वादौ प्रमुखाः वार्ताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य गच्छेत् लद्दाख इत्यत्र। सियाचिन् स्थितं बेस कैम्प इति सैन्यशिबिरम् अन्वीक्ष्य तत्र नियुक्तान् सैनिकान् सम्मिलेत् असौ। प्रधानमंत्री नरेंद्र मोदी अद्य पुणे नगरे भूमिगत मेट्रो सेवायाः कुर्यात् उद्घाटनम्। अथ च एलिवेटेड रूट इति ऊर्ध्वगामी मार्गस्य आधारशिलां स्थापयेत् असौ। प्रायः 22,000 कोट्यधिकरूप्यकाणां विभिन्न परियोजनानां प्रधानमंत्री कुर्यात् उद्घाटनं शिलान्यासं च। जम्मू कश्मीरे अद्य इतोपि वृद्धिं गच्छेत् निर्वाचनतापः। गृहमंत्री अथ वरिष्ठः भाजपेति दलस्य नेता अमित शाहः प्रचारयात्रा पञ्चकेन दलस्य पक्षे कुर्यात् प्रचारम्। तत्रैव हरियाणा राज्यस्य असन्द इत्यत्र नैर्वाचनिक प्रचारयात्रायां राहुल गांधी इत्येतेन सह पूर्व मुख्यमंत्री भूपेन्द्र हुड्डा, कुमारी शैलजा, रणदीप सुरजेवाला अपि भवेयुः सम्मिलिताः। महाराष्ट्रस्य अनेकेषु भागेषु प्रवर्तमानया वृष्ट्या संकटस्थितः पुनरुपस्थिता। मुंबई, पुणे, रायगढ़ इत्येतेषु स्थानेषु रक्तवर्णीया सञ्चेतना। मुंबई महानगरे तावत् सर्वे विद्यालयाः महाविद्यालयाः च भवेयुः पिहिताः। रेल व्योमयान सेवासु अपि परिवर्तनम्। फ्रांस, संयुक्त राज्य अमेरिका देशाभ्याम् इस्राएल देशस्य हिजबुल्लाह संघटनस्य च मिथः 21 दिनानां युद्धविरामाय सहमति प्रस्तावः उपस्थापितः। तत्रैव लेबनान देशे वर्धमान संघर्षेषु संयुक्त राष्ट्र सुरक्षा परिषदः उपवेशने प्रकटिता चिन्ता। चेस ओलंपियाड इत्यस्य शीर्ष क्रीडकानां सम्मानक्रमः प्रवर्तमानः। AICF इति संघेन कृता पुरस्कारोद्घोषणा। प्रथमवारं महिला पुरुषवर्गयोः दलाभ्यां जिते स्वर्णपदके। अथ वार्ताः विस्तृतीकृताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य लद्दाख स्थितं सियाचिन् सैनिकस्थात्रं गच्छेत्। अत्रान्तरे सा सैनिकैः समं संवादं साधयेत्। ध्येयं यत् सियाचिनं तत्स्थलम् अस्ति यद्धि जगतः सर्वाधिक उच्चदुर्गमयुद्धक्षेत्रत्वेन प्रसिद्धमस्ति। तत्र शून्यतः अपि अधिकाल्प तापमाने अथ कठिनपरिस्थितौ अस्माकं सैनिकाः देशस्य सुरक्षायै रताः भवन्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अथ रक्षामन्त्रिणा राजनाथसिंहेन अपि तत्र सुरक्षास्थितेः प्रत्यक्षाकलनार्थं सियाचिन् यात्रा समाचरिता आसीत्। प्रधानमंत्री नरेंद्र मोदी अद्य पुणे नगरं गच्छेत्। तत्र प्रधानमंत्री मोदी एकां जनसभां सम्बोधयेत्। सः नूतन भूमिगत मेट्रो वीथ्याः अपि उद्घाटनं कुर्यात्। एतदतिरिक्तं 622 कोटिमितराशेः विविधानां परियोजनानाम् उद्घाटनम् आधारशिलास्थापनं च कुर्यात्। प्रधानमंत्री भीदेवाड़ा स्थितस्य क्रांतिज्योति सावित्रीबाई फुले बालिका विद्यालयस्य स्मारकस्य शिलान्यासं कुर्यात्। प्रायः 63 कोटिमितराशेः स्वदेशे विकसितस्य परमरुद्र विशेषसंगणकत्रयं राष्ट्राय समर्पयेत्। हरियाणा विधानसभा निर्वाचनमालक्ष्य निर्वाचनप्रचारः तीव्रीभूतः अस्ति। एतन्मध्ये एव प्रधानमंत्री नरेंद्र मोदी गतदिवसे हरियाणा राज्यस्य सोनीपत जनपदस्य गोहाना विधानसभा क्षेत्रे नैर्वाचनिकीं जनसभां सम्बोधितवान्। प्रधानमंत्री मोदी तत्र हरियाणा प्रशासनस्य उपलब्धिः परिगणितवान्। असौ उक्तवान् यत् हरियाणा राज्यम् अधुना कृषिक्षेत्रे, उद्योगक्षेत्रे च देशस्य शीर्षराज्येषु स्वीयं स्थानमर्जयति। भाजपा सरकार में हरियाणा आज खेती और उद्योग दोनों मामलों में देश के टॉप राज्यों में
अपनी जगह बना रहा है। जब औद्योगिकरण बढ़ता है तो इसका सबसे अधिक फायदा गरीब को, किसान को और दलित को होता है। तत्रैव प्रधानमंत्री मोदी क्रीडाक्षेत्रे हरियाणा राज्यं भारताय पदकनिर्मिति केन्द्रत्वेन संसूचितवान्। सः कथितवान् यत् ओलम्पिक अथ पैरालम्पिक इत्येतासु प्रतियोगितासु भारतस्य ऐतिहासिके प्रदर्शने हरियाणा राज्यस्य क्रीडकानां महती भूमिका अस्ति। हरियाणा भारत की मेडल फैक्ट्री भी है। हाल में ओलंपिक्स और पैरालंपिक्स में भारत के शानदार प्रदर्शन में हरियाणा के खिलाड़ियों की बड़ी भूमिका रही है। अब भारत में हम 2036 में 2036 में ओलंपिक कराने के लिए प्रयास कर रहे हैं। इसका फायदा हरियाणा के नौजवानों को होगा। जम्मू कश्मीर क्षेत्रे विधानसभा निर्वाचनस्य द्वितीय चरणार्थं 26 विधानसभासनेषु गतदिवसे मतदानं सम्पन्नम्। प्रातः 7:00 सायं 6:00 मतदानं प्रचलितमासीत्। स्वतन्त्रं, निष्पक्षं, सुचारुतया च मतदानं सुनिश्चयनाय 45,000 नगरीय मतदानकेन्द्राणि अथ 44,200 ग्रामीण मतदानकेन्द्राणि स्थापितानि आसन्। एतस्मिन् चरणे पूर्वमुख्यमन्त्री उमर अब्दुल्लाह, JKPCC दलस्य अध्यक्षः तारिक हामिदः कर्राः तथा च भाजपादलस्य जम्मू कश्मीर प्रमुखः रविन्दर रैनाः, अल्ताफ बुखारी इत्येतान् समेत्य 39,200 प्रत्याशिनां भाग्यनिर्णयः भविष्यति। श्रीनगरे मतदानार्थं जनेषु अद्भुतः उत्साहः दृष्टिङ्गतः। श्रीनगरस्य जदीबल विधानसभायां जनाः मतदानं कर्तुं नौकायां मतदानकक्षं प्रति आगतवन्तः। जम्मू कश्मीर विधानसभायाः तृतीयान्तिमचरणाय भारतीय जनता पार्टी इति दलस्य वरिष्ठप्रचारकाः अनुक्रमं प्रचारे लग्नाः सन्ति। अत्र क्रमे राष्ट्रीयाध्यक्षः JP नड्डा, गृहमन्त्री अमित शाहः, उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः, केन्द्रीयमन्त्री शिवराज सिंह चौहानः अथ अन्ये अपि वरिष्ठनेतारः जनमतं प्राप्तुं प्रयासरताः सन्ति। तावत् केन्द्रीयः गृहमन्त्री अमित शाहः अद्य जम्मूकश्मीरे चिनानी, ऊधमपुर, बनी विधानसभासनानि समेत्य जसरोटा, झीरी, गढ़ विधानसभासनेषु 5 जनसभाः सम्बोधयेत्। ध्येयं यत् जम्मूकश्मीरे तृतीयचरणात्मकं मतदानम् अक्टोबर् मासस्य प्रथमे दिनाङ्के भविष्यति। भारतीय जनता पार्टी इति दलस्य राष्ट्रीयाध्यक्षः JP नड्डा ओडिशा छत्तीसगढ़ राज्ययोः यात्रां कुर्यात्। नड्डा उभयराज्ययोः आयोजिते दलस्य सदस्यताभियान कार्यक्रमे भागं गृह्णीयात्। दलस्य कार्यकर्तृणः च तत्र सम्बोधयेत्। एतदतिरिक्तं JP नड्डा ओडिशा राज्यस्य खोर्धा इत्यत्र डॉक्टर भीमराव अम्बेडकरस्य प्रतिमायां माल्यार्पणं कुर्यात्। तत्रैव छत्तीसगढ़स्य रायपुरे वीराङ्गना रानी दुर्गावती इत्यस्याः प्रतिमायामपि माल्यार्पणं कुर्यात्। हरियाणा विधानसभा निर्वाचनम् उद्दिश्य कांग्रेस दलेन सर्वात्मना प्रचारः क्रियते। राहुल गांधी अद्य करनाल क्षेत्रस्य असन्धस्थले अथ हिसार क्षेत्रस्य बरवाला-स्थले निर्वाचनजनसभाद्वयं सम्बोधयेत्। अत्रान्तरे प्रचाररतः 12 दिनानि यावत् दूरं गता सिरसा-स्थलस्य सांसदा कुमारी शैलजा अपि मञ्चे उपस्थिता स्यात्। देशे प्रतिवर्षम् अक्टोबर् मासस्य 8 दिनाङ्के भारतीय वायुसेना दिवसः आचर्यते। ऐषमः अपि भारतीय वायुसेना स्वीयं 92तमं स्थापनादिवसम् आचरिष्यति। तत्रैव आगामिनं वायुसेना दिवसमालक्ष्य भारतीय वायुसेनया एकं चलच्चित्रं प्रसारितमस्ति। एतस्मिन् चलच्चित्रे भारतीय वायुसेनायाः वीरभटानां प्रतिबद्धता निदर्शिता अस्ति। तेषां सेवाभावः, त्यागः, पराक्रमः च अस्माकम् आकाशस्य सुरक्षां सुनिश्चितां करोति। मुम्बै महानगरे अत्यधिकवृष्टिकारणेन सामान्यं जनजीवनम् अस्तव्यस्तमस्ति।
सम्पूर्णराज्ये प्रवर्तमानया वृष्ट्या जनाः जलपूरस्थितिं सम्मुखीकुर्वन्तः सन्ति। जलपूरस्थितिकारणेन राजमार्गेषु वाहनानां दीर्घावलिः दृश्यमाना अस्ति अथ वाहनसम्मर्दः जायमानः अस्ति। भारतीयेन ऋतुविज्ञानविभागेन बुधवासरे मुम्बै, ठाणे, पुणे, रायगढ़ इत्येतेषु स्थानेषु रक्तवर्णीया सञ्चेतना प्रकाशिता आसीत्। विभागेन तावत् लोकाः सावधानतया स्थातुं निर्दिष्टाः सन्ति। तत्रैव वृष्टिकारणेन रेलमार्गेषु अपि जलपूरस्थितिः अस्ति। एतेन च लोकल् ट्रेन् इति परिवहनसेवायाः सञ्चालनं प्रभावितमस्ति। तत्र मुम्बै महानगरमतिरिच्य मराठवाड़ा अथ महाराष्ट्रस्य पश्चिमभागे अपि अतिवृष्टिः जायमाना अस्ति। राज्ये तावत् वृष्टिकारणेन प्रकाशितां रक्तवर्णीयां सञ्चेतनामालक्ष्य मुम्बै महानगरे अद्य सर्वविद्यालयाः महाविद्यालयाः च पिहिताः भवेयुः। विषमवातावरणेन च एतावता व्योमयानसेवासु अपि परिवर्तनम् आलक्ष्यते। सितंबर मासस्य 17 दिनाङ्कतः अक्टोबर मासस्य 2 दिनाङ्कं यावत् देशे स्वच्छता ही सेवा इति पाक्षिकायोजनम् आचर्यते। एतदन्तर्गतं विभिन्नस्थानेषु प्राशासनिक अप्राशासनिकसंस्थाभिः स्वच्छताकार्यक्रमाः आयोज्यन्ते। एतस्यां शृङ्खलायाम् अल्पसङ्ख्यककार्यमन्त्रालयस्य परिसरे अपि स्वच्छताभियानम् आयोजितम्। एतस्मिन् केन्द्रीय अल्पसङ्ख्यककार्यमन्त्री किरेन रिजिजुः, राज्यमन्त्री जॉर्ज कुरियन इत्यसौ, मन्त्रालयस्य सचिवः, अन्ये च कर्मचारिणः उपस्थिताः आसन्। एतस्मिन् अवसरे केन्द्रीयमन्त्री किरेन रिजिजुः उक्तवान् यत् न केवलं गृहे अपि तु कार्यालये बहिः परितः च स्वच्छता सुनिश्चिता भवेत्। स्वच्छता ही सेवा का कार्यक्रम किया है। ये नियमित रूप से करते हैं और समय समय में टाइम निकल करके अपना अधिकारियों के साथ में भी और हमारे जितने भी सब्सिडरी ऑर्गेनाइजेशंस हैं सबके साथ मिलकर करते रहते हैं। 2014 के बाद सफाई का अभियान जो चला है वो स्वच्छ भारत अभियान इसके नाम से अब गांव-गांव पहुंच चुके हैं। फिर भी ये करते रहना चाहिए, चाहे घर में हो या ऑफिस में हो, सफाई का काम चलते रहना चाहिए। और स्वच्छता जो है हमारा जीवन का एक हिस्सा है, अभियान है। मैं सबको अपने मंत्रालय में जितने भी कर्मचारी हैं सबको मैं धन्यवाद देता हूं कि स्वच्छता ही सेवा इस अभियान को दिल से चलाया है और सबने योगदान दिया है और ये आगे जारी रहेगा। इस्राएल देशस्य हिजबुल्लाह संघटनस्य च मिथः 21 दिनानां युद्धविरामाय सहमतिप्रस्तावः फ्रांस, संयुक्तराज्य अमेरिका देशाभ्याम् उपस्थापितः गतः। लेबनान देशे वर्धमानान् संघर्षान् अवलोक्य एताभ्यां देशाभ्यां संयुक्तराष्ट्रसुरक्षापरिषदः उपवेशने चिन्ता अपि प्रकटिता अस्ति। शतरंज ओलंपियाड प्रतियोगितायां भारतस्य ये क्रीडकाः स्वर्णपदकानि जितवन्तः ते बुधवासरे दिल्ल्यां भारतीय शतरंज संघेन सम्मानिताः। एतस्मिन् अवसरे शतरंज संघेन भारतीयदलस्य प्रत्येकं सदस्याय 25 लक्षरूप्यकाणां, प्रशिक्षकाय 15 लक्षरूप्यकाणां, दलप्रमुखाय 10 लक्षरूप्यकाणां, सहायकप्रशिक्षकाय 7.5 लक्षरूप्यकाणां पुरस्कारघोषणा कृता अस्ति। दलस्य विजये महत्वपूर्णां भूमिकां निर्वहन् डी गुकेशः उक्तवान् यत् भारतमधुना शतरंज क्रीडायां सशक्तं जातं। प्रथमवारं शतरंज ओलंपियाड प्रतियोगितायां पुरुष-महिला-वर्गयोः स्वर्णपदकानि प्राप्तुं भारतं सफलमभवत्। चेन्नईनगरे आयोजिते अन्तिमे संस्करणे भारतस्य पुरुष-महिला-दलाभ्यां कांस्यपदकं जितम् आसीत् इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।